श्रीविष्णुस्तुतिः। अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः। मनः स्मरेता सुपतेर्गुणास्ते गृणीत वा कर्म करोतु कायः। न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वा विरहय्यकाङ्क्षी। अजातपक्ष्या इव मातरं खगाः स्तन्यं यथा वत्स्तरराशुधार्तः प्रियं प्रियेव व्युषितं विषण्णा मनोरविन्दाक्ष्यदिदृक्ष्यते त्वाम् ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेः श्वासक्तचित्तस्य न नाथ भूयात्। अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः। मनः स्मरेता सुपतेर्गुणास्ते गृणीत वा कर्म करोतु कायः। न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वा विरहय्यकाङ्क्षी। अजातपक्ष्या इव मातरं खगाः स्तन्यं यथा वत्स्तरराशुधार्तः प्रियं प्रियेव व्युषितं विषण्णा मनोरविन्दाक्ष्यदिदृक्ष्यते त्वाम् ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेः श्वासक्तचित्तस्य न नाथ भूयात्। अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः। मनः स्मरेता सुपतेर्गुणास्ते गृणीत वा कर्म करोतु कायः। न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वा विरहय्यकाङ्क्षी। अजातपक्ष्या इव मातरं खगाः स्तन्यं यथा वत्स्तरराशुधार्तः प्रियं प्रियेव व्युषितं विषण्णा मनोरविन्दाक्ष्यदिदृक्ष्यते त्वाम् ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः
त्वन्माययात्मात्मजदारगेः श्वासक्तचित्तस्य न नाथ भूयात्। अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः। मनः स्मरेता सुपतेर्गुणास्ते गृणीत वा कर्म करोतु कायः। न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वा विरहय्यकाङ्क्षी। अजातपक्ष्या इव मातरं खगाः स्तन्यं यथा वत्स्तरराशुधार्तः प्रियं प्रियेव व्युषितं विषण्णा मनोरविन्दाक्ष्यदिदृक्ष्यते त्वां ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेः श्वासक्तचित्तस्य न नाथ भूयात्। अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः। मनः स्मरेता सुपतेर्गुणास्ते गृणीत वा कर्म करोतु कायः। न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वा विरहय्यकाङ्क्षी। अजातपक्ष्या इव मातरं खगाः स्तन्यं यथा वत्स्तरराशुधार्तः प्रियं प्रियेव व्युषितं विषण्णा मनोरविन्दाक्ष्यदिदृक्ष्यते त्वां ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेः श्वासक्तचित्तस्य न नाथ भूयात्। अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः। मनः स्मरेता सुपतेर्गुणास्ते गृणीत वा कर्म करोतु कायः। न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वा विरहय्यकाङ्क्षी। अजातपक्ष्या इव मातरं खगाः स्तन्यं यथा वत्स्तरराशुधार्तः प्रियं प्रियेव व्युषितं विषण्णा मनोरविन्दाक्ष्यदिदृक्ष्यते त्वां ममोत्तमश्लोकजनेषु सख्यं
संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेः श्वासक्तचित्तस्य न नाथ भूयात्। अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः। मनः स्मरेता सुपतेर्गुणास्ते गृणीत वा कर्म करोतु कायः। न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वा विरहय्यकाङ्क्षे। अजातपक्ष्या इव मातरं खगाः स्तन्यं यथा वत्स्तरराशुधार्तः प्रियं प्रियेव व्युषितं विषण्णा मनोरविन्दाक्ष्य दिदृक्ष्यते त्वाम्। ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेः श्वासक्तचित्तस्य न नाथ भूयात्। अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः। मनः स्मरेता सुपतेर्गुणास्ते गृणीत वा कर्म करोतु कायः। न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वा विरहय्यकाङ्क्षे। अजातपक्ष्या इव मातरं खगाः स्तन्यं यथा वत्स्तरराशुधार्तः प्रियं प्रियेव व्युषितं विषण्णा मनोरविन्दाक्ष्य दिदृक्ष्यते त्वाम्। ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेः श्वासक्तचित्तस्य न नाथ भूयात्। अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः। मनः स्मरेता सुपतेर्गुणास्ते गृणीत वा कर्म करोतु कायः। न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वा विरहय्यकाङ्क्षे। अजातपक्ष्या इव मातरं खगाः स्तन्यं यथा वत्स्तरराशुधार्तः प्रियं प्रियेव व्युषितं विषण्णा मनोरविन्दाक्ष्य दिदृक्ष्यते त्वाम्।
ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेः श्वासक्तचित्तस्य ननाथ भूयात्। अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः। मनः स्मरेतासु पतेर्गुणास्ते गृणीत वा कर्म करोतु कायः। न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वा विरहय्यकाङ्क्षी। अजातपक्ष्या इव मातरं खगाः स्तन्यं यथा वत्स्तरराशुधार्तः प्रियं प्रियेव व्युषितं विषण्णा मनोरविन्दाक्ष्यदिदृक्ष्यते त्वाम् ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेः श्वासक्तचित्तस्य ननाथ भूयात्। अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः। मनः स्मरेतासु पतेर्गुणास्ते गृणीत वा कर्म करोतु कायः। न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वा विरहय्यकाङ्क्षी। अजातपक्ष्या इव मातरं खगाः स्तन्यं यथा वत्स्तरराशुधार्तः प्रियं प्रियेव व्युषितं विषण्णा मनोरविन्दाक्ष्यदिदृक्ष्यते त्वाम् ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेः श्वासक्तचित्तस्य ननाथ भूयात्। अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः। मनः स्मरेतासु पतेर्गुणास्ते गृणीत वा कर्म करोतु कायः। न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वा विरहय्यकाङ्क्षी। अजातपक्ष्या इव मातरं खगाः स्तन्यं यथा वत्स्तरराशुधार्तः प्रियं प्रियेव व्युषितं विषण्णा
मनोरविन्दाक्ष्य दिदृक्ष्यते त्वां ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेः श्वासक्तचित्तस्य न नाथ भूयात्। अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः। मनः स्मरेतासु पतेर्गुणास्ते गृणीत वा कर्म करोतु कायः। न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वा विरहय्यकाङ्क्षे। अजातपक्ष्या इव मातरं खगाः स्तन्यं यथा वत्स्तरराशुधार्तः प्रियं प्रियेव व्युषितं विषण्णा मनोरविन्दाक्ष्य दिदृक्ष्यते त्वां ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेः श्वासक्तचित्तस्य न नाथ भूयात्। अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः। मनः स्मरेतासु पतेर्गुणास्ते गृणीत वा कर्म करोतु कायः। न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वा विरहय्यकाङ्क्षे। अजातपक्ष्या इव मातरं खगाः स्तन्यं यथा वत्स्तरराशुधार्तः प्रियं प्रियेव व्युषितं विषण्णा मनोरविन्दाक्ष्य दिदृक्ष्यते त्वां ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेः श्वासक्तचित्तस्य न नाथ भूयात्। अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः। मनः स्मरेतासु पतेर्गुणास्ते गृणीत वा कर्म करोतु कायः। न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वा विरहय्यकाङ्क्षे। अजातपक्ष्या इव मातरं खगाः स्तन्यं यथा वत्स्तरराशुधार्तः
प्रियं प्रियेव व्युषितं विषण्णा मनोरविन्दाक्ष्यदिदृक्ष्यते त्वां ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेः श्वासक्तचित्तस्य ननाथ भूयात्। अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः मनः स्मरेता सुपतेर्गुणास्ते गृणीत वा कर्म करोतु कायः न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वा विरहय्यकाङ्क्षे अजातपक्ष्या इव मातरं खगाः स्तन्यं यथा वत्स्तरराशुधार्तः प्रियं प्रियेव व्युषितं विषण्णा मनोरविन्दाक्ष्यदिदृक्ष्यते त्वां ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेः श्वासक्तचित्तस्य ननाथ भूयात्। अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः मनः स्मरेता सुपतेर्गुणास्ते गृणीत वा कर्म करोतु कायः न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वा विरहय्यकाङ्क्षे अजातपक्ष्या इव मातरं खगाः स्तन्यं यथा वत्स्तरराशुधार्तः प्रियं प्रियेव व्युषितं विषण्णा मनोरविन्दाक्ष्यदिदृक्ष्यते त्वां ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेः श्वासक्तचित्तस्य ननाथ भूयात्। अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः मनः स्मरेता सुपतेर्गुणास्ते गृणीत वा कर्म करोतु कायः न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वा विरहय्यकाङ्क्षे अजातपक्ष्या इव मातरं खगाः
स्तन्यं यथा वत्स्तरराशुधार्तः प्रियं प्रियेव व्युषितं विषण्णा मनोरविन्दाक्ष्य त्वां ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेः श्वासक्तचित्तस्य ननाथ भूयात्।